अन्यकृत्यलोकाशदोषप्रसङ्गात् प्रथमाध्याये जगत्कारणवादिवाक्यानां ब्रह्मणि समन्वयः वर्तते। अतः समन्वयाध्यायः इति नाम। जगत्कारणवादिवाक्यानां ब्रह्मण्येव समन्वयः, ब्रह्मभिन्ने न समन्वयः, ब्रह्मणि समन्वये एव एतत् सर्वं तत्र विचारितवन्तः। एवञ्च जगत्कारणत्वं ब्रह्मणः स्थापितम्। इतः परं यद् जगत्कारणत्वं ब्रह्मणः स्थापितं तत् अस्मिन् अविरोधाध्याये स्थिरीक्रियते। स्थूलाघातक्रमेण चिरयति कथितं ब्रह्मणः कारणत्वम् अभिवर्तरम्। स्थूलाघातक्रमः नाम स्थूलनिखनन्यायः इति उच्यते। स्थूल कस्मिंश्चित् गर्ते स्थाप्यते, कश्चित् गर्तविशेषः तत्र स्थूल स्थाप्यते। स्थापनानन्तरं तावत् त्यक्तव्यमेव, परन्तु न त्यज्यते। एवं हस्तेन चालनं क्रियते। चालनं कृत्वा कथम् अस्ति, दृढम् अस्ति वा इति एकवारं दृश्यते किल। तदेव स्थूलानिखनन्यायः, स्थूलानिखननन्यायः, स्थूलाघातन्यायः। अत्र ब्रह्मणा यद् जगत्कारणत्वम् उक्तं तत् परामृश्यते, विमृश्यते। प्रथमतः अयं पादः स्मृतिपादः। अस्मिन् पादे सांख्यादिस्मृतिभिः उक्तस्य ब्रह्मनिष्ठजगत्कारणत्वस्य विरोधः अस्ति वा इति विचार्यते। द्वितीयपादः तर्कपादः। तत्र ब्रह्मणः जगत्कारणत्वं स्थापयितुं परमतनिराकरणं क्रियते। परमतनिराकरणं न क्रियते चेत् कदाचित् परमतप्रक्रियायाः निराकरणाभावे परमत अवलोकनं येन क्रियते तेन कदाचित् तत्र श्रद्धा ईषति यदि जायेत तर्हि स्वसिद्धान्ते श्रद्धावैकल्योऽपि ईषत् जायेत। अतः परमतप्रक्रियायाः खण्डनं कर्तव्यमिति द्वितीयपादः। तृतीयपादः चतुर्थपादश्च कार्यता या ब्रह्म निरूपिता जगति उक्ता सा कार्यता जगत् सामान्य इति निरूप्यते। वेदादीनां जगत्कारणत्वमस्ति वा कार्यता विशोधनं क्रियते। कथं तत्र वेदादीनां कारणत्वम्, आत्मनः कारणत्वमस्ति वा, प्रसंगाद आत्मना कर्तृत्वं, नित्यकर्तृत्वं पराधीनं वा, एतत् सर्वं विचारितं तृतीयपादे। प्राणपादः इति चतुर्थपादः। तत्रापि इन्द्रियाणाम् अन्येषां कार्यत्वं किं रूपम् इति विचार्यते। एवमस्ति स्थितिः अविरोधाध्याये। प्रथमाधिकरणं स्मृत्यधिकरणम्। स्मृत्यनवकाशदोषप्रसङ्ग इत्येतत् न अन्यस्मृति अनवकाशदोषप्रसङ्गादिति। प्रथमाध्याये किमुक्तं प्रत्यक्षादिप्रमाणगोचरात् अचेतना तत्संसृष्टा तद्वियुक्ताच्च चेतना अर्थान्तरभूतं निरस्त निखिल अविद्यादि अपरुषार्थगन्धम् अनन्तज्ञानानन्दैकतानम् अपरिमितोदारगुणसागरं निखिल जगदेक कारणं सर्वान्तरात्मभूतं ब्रह्म वेदान्तवेद्यम् इत्युक्तम्।
अत्र गणानां सार्थक्यं ज्ञायते एव प्रत्यक्षादि प्रमाणगोचरात् अचेतनात् तत्संसृष्टात् संसारिणः तद्वियुक्तात् शुद्धचेतनात् अर्थान्तरभूतं निरस्त निखिल अविद्यादि अपुरुषार्थगन्धम् इदं तावत् अपहलपात्मत्वादि श्रुत्यर्थः अन्तस्तद्धर्मोपदेशादि इत्यादिषु अधिकरणेषु उक्तः। तो इत्यादिषु अधिकरणेषु इदम् उक्तमस्ति। अनन्तज्ञानानन्दैकतारम् अनन्तज्ञानानन्दैकस्वरूपम् इदमपि तत्र तत्र अधिकरणे उक्तमेव। अपरिमितोदारगुणसागरम् इत्यस्ति। अपरिमितोदारगुणसागरः इति प्रयोगः स्यात्। गजवन्तः पुंसि इत्यस्ति किल, पुंस्यः भवति गजन्तशब्दः गजपा पुंसि गज अज अपाः पुंसि इत्यस्ति। तत्र सागरः इति प्रयोगः साधु, परन्तु सागरम् इत्यस्ति। अत एव श्रुतप्रकाशिकायां सागरशब्देन समूहो योषितः अपरिमितः उदारगुणसागरः यस्येति बहुव्रीः। निखिल जगदेक कारणं सर्वान्तरात्मभूतं ब्रह्म वेदान्तवेद्यम् इत्युक्तम्। अनन्तरम् अस्य अर्थस्य संभावनीय समस्त प्रकार दुर्दर्शनत्व प्रतिपादनाय द्वितीयः अध्यायः आरभ्यते। अस्य अर्थस्य ब्रह्मैव जगत्कारणं तच्च ब्रह्म एतादृशं वर्तते तदेव जगत्कारणं ब्रह्म वेदान्तवेद्यम्। तत्र प्रथमाध्याये जगत्कारणस्य वेदान्तवेद्यत्वं तत्र तत्र अधिकरणे उक्तमेव। स वै वेदितव्यः इत्यादौ ईक्षितकर्मव्यपदेशात् सह ध्यायते इत्युक्तं किल। तत्र ध्यायते इत्युक्तं वा ध्यायति वा ध्यायीते यः पुनरेकं त्रिमात्रेण अभिध्यायति वा ध्यायति शब्दः वर्तते। एवञ्च वेदान्तवेद्यत्वं सर्वेष्वपि अधिकरणेषु उक्तमेव, न केवलं कारणत्वम् उक्तम्। संभावनीय समस्त प्रकार दुर्दर्शनत्व संभाविताः ये समस्त प्रकार तैः अयम् अर्थः दुर्दर्शः नाम चालयितुं न शक्यते इति प्रतिपादनार्थं द्वितीयोऽध्यायः आरभ्यते। प्रथमं तावत् कापिलस्मृति विरोधात् वेदान्तानाम् अवत्परत्वम् आशङ्क्य निराक्रियते। प्रथमं कापिलस्मृतिः सांख्यस्मृति विरोधात् वेदान्तानाम् असत्परत्वम् आशङ्क्य निराक्रियते। सांख्यस्मृति विरोधात् वेदान्तानाम् असत्परत्वं ब्रह्मपरत्वाभावः आशङ्कितः अनन्तरं निराक्रियते। कापिलस्मृतिः सांख्यस्मृतिविरोधः वर्तते। सांख्यस्मृतौ तु ब्रह्मणा जगत्कारणत्वं नोक्तं, तत्र प्रधानस्यैव जगत्कारणत्वम् उक्तं। तत्र वेदान्तार्थः तद्विरुद्धः वर्तते। कापिलस्मृतिविरोधात् वेदान्तः असत्परः ब्रह्मपरः न। कश्चित् प्रश्नः भवति, सामान्यप्रश्नः। वेदान्तः नाम उपनिषदः, श्रुतिः। स्मृतिविरोधे श्रुतिः अन्यथा ज्ञेया वा? कथं स्मृतिविरोधात् श्रुतेः अन्यपरत्वम् उक्तं हि विरोधे तु अनपेक्षं स्यात् असति ह्यनुमानम्। तत्र विरोधे तु
अनपेक्षं च श्रुतिस्मृत्योः विरोधे अनपेक्षं स्वतन्त्रं यद्भवति तदेव प्रमाणम्। असतिः विरोधाभावे अनुमानं भवति, मूलभूतश्रुत्यनुमानं इति पूर्वतन्त्रे उक्तमेव किल। तर्हि श्रुतिविरुद्धायाः स्मृतेः कथम् आदरणीयत्वम्? अनादरणीयत्वमेव किल चेत् सत्यम्। औदुम्बरीं स्पृष्ट्वा उद्गायेत्यादिषु स्वतः अर्थनिश्चयसम्भवात् तद्विरुद्धा स्मृतिः अनादरणीयैव। औदुम्बरीं स्पृष्ट्वा उद्गायेत् इत्यादिषु स्वतः अर्थनिश्चयः भवति, अतः तद्विरुद्धा स्मृतिः अनादरणीया। औदुम्बरीं स्पृष्ट्वा उद्गायेत् इति वाक्यं श्रूयते। तद् वाक्यश्रवणे तावत् अर्थज्ञानं भवति, तद्विरुद्धा स्मृतिः अनादरणीया। इह तु वेदान्तवेद्यतत्त्वस्य दुरवबोधत्वेन, अत्र तु वेदान्तवेद्यं तत्त्वं दुरवबोधं वर्तते। दुरवबोधं भवति इति कृत्वा परमर्षिप्रणीतस्मृतिविरोधे सति अयमर्थ इति निश्चयायोगः न वेदान्तवेद्यतत्त्वं। वेदान्तः पठितः, परन्तु तत्त्वम् इदमिति निश्चेतुं न शक्यते। तर्हि चलनयोग्यं वर्तते, चालयितुं शक्यते। तदानीं परमऋषिः कपिलप्रणीतस्मृतिविरोधे अयमर्थः इति निश्चयः असम्भवी। स्मृत्या श्रुतेः असत्परत्व उपादनम् अविरुद्धम्। तत्र भावप्रकाशिकायाम् उक्तमस्ति, इदम् अवश्यं भवद्भिः ज्ञेयम्। श्रुतिस्मृत्योः न श्रुतित्वस्मृतित्वकृतं नेतं प्राबल्य दौर्बल्यम्। श्रुतित्वादेव प्रबलम्, स्मृतित्वादेव दुर्बलमिति नास्ति। अपि तु श्रुतिस्मृत्योर्विरोधे श्रुतिर्बलीयसी उत्सर्गः। क्वचित् बलाबलवैपरीत्यमपि भवति। अतः वेदं कृत्वा वेदं करोति इत्यत्र श्रुत आचामेदिति स्मृतिः प्रबला इत्युच्यते। यथोक्तं वार्तिककारैः अत्यन्तबलवन्तोऽपि पौरजानपदा जनाः दुर्बलैरपि बाध्यन्ते पुरुषैः पार्थिवाश्रितैः। दुर्बलस्य प्रमाणस्य बलवान् आश्रयो यदा तदा हि विपरीतत्वं शिष्टागोपे यथोदितं। शिष्टागोपाधिकरणे यथा उक्तम् इति। तद्वद् इहापि व्यवस्थितार्थत्वरूपम् अन्यद् बलाबलवैपरीत्य कारणमस्ति। इदं भवद्भिः सम्यक् ज्ञात्वा स्थापनीयम्। तद्वद् इहापि व्यवस्थितार्थत्वरूपम् अन्यद् बलाबलवैपरीत्य कारणमस्ति। आनर्थक्यप्रतिष्ठानां विपरीतं बलाबलम्। श्रुत्यपेक्षया लिङ्गं दुर्बलं, लिङ्गापेक्षया वाक्यं दुर्बलं, परन्तु आनर्थक्ये सति विपरीतं बलाबलम् इत्युक्तम्। तद् बलाबलाधिकरणे तदुक्तमस्ति। तद्वत् अत्रापि बलाबलवैपरीत्य कारणं वर्तते। श्रुतिः अव्यवस्थितार्था, स्मृतिः व्यवस्थितार्था भवति। यद्रूपं भवति यदुक्तं भवति। आमऋषिप्रणीत स्मृतिविरोधे श्रुतीनाम् असत्परत्वम्
भवति? अत्र प्रश्नः उपनिषदः कश्चिदर्थः ज्ञायते। सांख्यस्मृतेः कश्चिदर्थः ज्ञायते। तर्हि श्रुतेः यः अर्थः ज्ञायते सः अर्थः त्यक्तव्यः, प्रतीयमानः अर्थः त्यक्तव्यः। सांख्यस्मृति अनुसारेण श्रुतेः अर्थनिर्णयः कर्तव्यः इति। अत्र प्रश्नः भवति, श्रुतेः यः प्रतीयमानः अर्थः तदनुसारेण सांख्यस्मृतेः अन्यार्थवर्णनं कुतो न भवति? उभयोर्मध्ये कस्यचित् गौणार्थकत्वं वक्तव्यं। सांख्यस्मृतेः तत्कुतः न भवति इति प्रश्नः। तदर्थं यदुक्तं भवति। पूर्वं किमुक्तम्? अव्यवस्थितार्थकत्व व्यवस्थितार्थकत्वरूप प्रमेय बलाबलं तत्र अव्यवस्थितार्थकत्व व्यवस्थितार्थकत्वरूपं बलाबलवैपरीत्ये कारणमस्ति। श्रुतेः अयमेव अर्थः इति निश्चेतुं न शक्यते। सांख्यस्मृतेस्तावत् व्यवस्थितार्थकत्वं वर्तते, व्यवस्थितार्थकत्वं वर्तते इति पूर्वम् उक्तम्। तत् भावप्रकाशिकाम् अनुसृत्य उक्तमस्ति। तत् यदुक्तं भवति इति अनन्तरं योजनीयं वर्तते। मूलपाठः कः वर्तते? अर्थनिश्चायकत्वं श्रुतेः नास्ति, अयम् आशयः औलुम्बनीं स्पृष्ट्वा उद्गायेत् इत्यत्र इतरनिरपेक्षम् अर्थनिश्चायकत्वं श्रुतेः वर्तते। अतः तद्विरुद्धस्मृतिः अनादरणीया इति। प्रकृते तावत् इतरनिरपेक्ष अर्थनिश्चायकत्वं श्रुतेः नास्ति उपनिषदः। अतः व्यवस्थितार्थकत्व अभावः श्रुतेः व्यवस्थितार्थकत्वं वर्तते सांख्यस्मृतेः। अतः विपरीतं बलाबलम् इति महाप्रकाशिकायां यदुक्तं तद् अत्रैव योजयितुं शक्यते, अनन्तरं योजनीयम् इति नास्ति। यदुक्तं भवति तेन किम् उच्यते? कुतः सांख्यस्मृति अनुसारेण वेदान्तार्थः अन्यथा उच्यते? वेदान्तानुसारेण सांख्यस्मृतेः अन्यार्थकत्वं कुतो न उच्यते? चेत् कुतो उच्यते? सांख्यस्मृति अनुसारेणैव वेदान्तस्य अर्थवर्णनं कर्तव्यम्। वेदस्य अन्यथा अर्थं वक्तुमेव न शक्यते। तत्र अयमेव अर्थः इति निश्चयः नास्ति। निश्चयः अस्ति चेदेव अयं न अर्थः भवेत्, अन्यथा अयं करणीयः। प्रतीयमानः यः अर्थः वर्तते तमर्थमनुसृत्य कापि स्मृतेः गौणार्थकत्वं स्वीक्रियताम् मध्ये शङ्का। तत्र स्पष्टीकरोति
वेदे भागद्वयम्। प्रथमभागे अग्निहोत्रम्, दशपूर्णमासौ, ज्योतिष्टोमः एवमादीनि बहूनि कर्माणि अभ्युदय साधनानि उक्तानि। अभ्युदय साधनानि तानि कर्माणि यथावत् कपिलेन अंगीकृतानि। श्रुति स्मृति इतिहास पुराणेषु ऋषिं प्रसूतं कपिलम् इति आप्तत्वेन अयं कपिलः संकीर्तितः। ऋषिं प्रसूतं कपिलं यस्तमग्रे ज्ञानैर्विभक्ति न जायमानं न पश्येत् इति वाक्यं वर्तते। हिरण्यगर्भः यथा जायमानावस्थायां भगवत्कटाक्ष लब्ध ज्ञानवान्, हिरण्यगर्भः यथा जायमानावस्थायां लब्ध भगवत्कटाक्ष जनित ज्ञानवान्, तद्वत् कपिलोऽपि संकीर्तितः इति। जायमानकटाक्षम् इत्युक्ते जायमानकटाक्षः इति कटाक्षशब्दात् लिखने जायमानकटाक्षं भाषायाम् उच्यते। जायमानं जायमानं पुरुषं यं पश्येत् मधुसूदनः, यं पश्येत् मधुसूदनः सात्विकः स च विज्ञेयः स वै मोक्षार्थचिन्तकः इति। तदेव जायमानकटाक्षः इति उच्यते। तथा कपिलः प्रसिद्धः, आप्तत्वेन संकीर्तितः। सः तादृशः कपिलः परमनिश्रेयस तत्साधन अवबोधित्वेन उपनिबद्ध स्मृत्युपब्रह्मणेन विना अल्पश्रुतैः मन्दमतिभिः वेदान्तार्थनिष्ठया कर्तुं न शक्यते इति अयमाशयः। अयं कपिलः प्राचीनभागवदितानि अभ्युदय साधनानि निखिलानि कर्माणि यथावत् स्वीकरोति। तेन तत्र स्मृतिः काचित् रचिता, उपब्रह्मणरूपा स्मृतिः। सा स्मृतिः परमनिश्रेयस तत्साधन अवबोधिनी वर्तते। परमनिश्रेयस तत्साधन अवबोधित्वेन तेन ऋषिणा स्मृतिः रचिता। तज्जनित उपब्रह्मणं विना अल्पश्रुतैः वेदान्तार्थनिष्ठया कर्तुं न शक्यते। उपब्रह्मणं नाम उपब्रह्मणं वेदान्तार्थ वेदवाक्यार्थ विशदीकरणम्। उपब्रह्मणं नाम अवगत वेद वदन्तु स्वावगत। उपब्रह्मणं नाम वेदवाक्यार्थ विशदीकरणम् इति सामान्यतः भाष्यकारैः किमुक्तम्?
उपब्रह्मणं नाम विदित सकल वेद तदर्थानां स्वयोग महिम साक्षात्कृत वेद तत्वार्थानां वाक्यैः स्वावगत वेदवाक्यार्थ व्यक्तीकरणम् इति भाष्यम्। उपब्रह्मणं नाम विदित सकल वेद तदर्थानां स्वयोग महिम साक्षात्कृत वेद तत्वार्थानां वाक्यैः स्वावगत वेदवाक्यार्थ व्यक्तीकरणम्। एवमेव जिज्ञासाधिकरणे उक्तम्। ज्ञानस्वरूपम् इति श्रीविष्णुपुराण श्लोकार्थवर्णने इतिहासपुराणाभ्याम् एवं ब्रह्मयेत् इति श्लोकं विलिख्य भगवता एवं भाषितम्। अल्पश्रुतैः मन्दमतिभिः वेदान्तार्थनिश्चययोगात् यथाश्रुतार्थग्रहणे च आप्तप्रणीताया सांख्यस्मृते सकलाया एव अनवकाशप्रसङ्गाच्च तर्हि उच्यते सांख्यस्मृत्या उपब्रह्मणं कर्तव्यम्। सांख्यस्मृत्या उपब्रह्मणं क्रियते चेत् किं लभ्यते? सांख्यस्मृत्या उपब्रह्मणं क्रियते चेत् यथाश्रुतार्थप्रहाणं भवति। यदि यथाश्रुतार्थस्य क्रियते तर्हि समस्तायाः सांख्यस्मृतेः अनवकाशप्रसङ्गः। अयं समीचीनः विषयः। यदि सांख्यस्मृतिः आश्रीयते तर्हि सांख्यस्मृतेः बलेन वेदान्तार्थः अस्माभिः यदि निर्णीयते तर्हि सांख्यस्मृतिः सावकाशः भवति। कुत्र? वेदान्तविषये अथवा ब्रह्मविषये। आत्मविषये सांख्यस्मृतेः सावकाशत्वं भवति। सांख्यस्मृतिस्तु कर्मकाण्डविषये नास्ति, आत्मविषये वर्तते। आत्मविषये तस्याः सावकाशत्वं भवति। यदि सांख्यस्मृतिः नाश्रीयते तर्हि सकलापि सांख्यस्मृतिः अनवकाशः भवति, व्यर्थः भवति। श्रुतिः अनवकाशः भवति इति वक्तव्यं किल? सांख्यस्मृतेः यथाश्रुतार्थग्रहणे श्रुतिः अनवकाशः भवति। श्रुतेः अनवकाशत्वं न भवति। श्रुतेः यथाश्रुतार्थग्रहणे सांख्यस्मृतिः व्यर्था भवति। सांख्यस्मृतिः आत्मतत्त्वविषयिण्येव भवति। तर्हि आत्मतत्त्वविषये सांख्यस्मृतिः नाश्रीयते चेत् समस्ता सांख्यस्मृतिः व्यर्था भवति, अनवकाशः भवति। तदेव सूत्रकारेण उक्तं स्मृत्यनवकाश दोषप्रसङ्गः इति। तत्र उच्यते एवं भवता यदि उच्यते तर्हि ब्रह्मैककारणत्ववादिन्यः मन्वादिस्मृतयः सन्ति किल, तासाम् अवकाशत्वं भविष्यति। सांख्यस्मृतिः पुरुष अधिष्ठित प्रधानकारणत्ववादिनी, तस्याः आश्रयेण यदि क्रियते तर्हि मन्वादिस्मृतीनां ब्रह्मैककारणत्ववादिनीनाम् अनवकाशदोषः भविष्यति। चेत् न मन्वादिस्मृतयः धर्मप्रतिपादनमपि कुर्वन्ति, आत्मतत्त्वप्रतिपादनमपि कुर्वन्ति। धर्मप्रतिपादन अंशे धर्मप्रतिपादन पर प्राचीनभाग उपब्रह्मण एव सावकाशत्वात्।
धर्म प्रतिपादन परः प्राचीन भाग प्रथम भाग कर्मकांड भाग तदुपब्रह्मणे मन्वादिस्मृतयः सावकाशः अस्यास्तु कृष्णायाः तत्त्वप्रतिपादनपरत्वात् सांख्यस्मृते तथा अनभ्युपगमे निरवकाशत्वेन स्यात् तदिदमाशङ्कते स्मृत्यावकाशदोषप्रसङ्गैः चेत् तत्त्वोत्तरम् न अन्यस्मृत्यावकाशदोषप्रसङ्गादिति न अन्यस्मृत्यावकाशदोषप्रसङ्गादिति अन्या हि मन्वादिस्मृतयः ब्रह्मैककारणतां वदन्ति अन्या हि मन्वादिस्मृतयः ब्रह्मैककारणतां वदन्ति सावकाशत्व निरवकाशत्व न्यायः इत्यस्य सावकाशत्व निरवकाशत्व विषये बहु वक्तुं शक्यते बहु उदाहरणानि वक्तुं शक्यन्ते पदे जुहोति आहवनीये जुहोति आहवनीये जुहोति इति वाक्यं पद व्यतिरिक्ते सावकाशः तत् पदभोस्तावत् निरवकाशः पदशास्त्रं निरवकाशः आहवनीयशास्त्रं सावकाशः पदशास्त्रं तावत् पदे एव प्रवर्तते पदशास्त्रं पदे एव प्रवर्तते पदशास्त्रं पदे एव प्रवर्तते यदि पदशास्त्रं आहवनीयशास्त्रं सार्वत्रिकं स्वीक्रियते तर्हि पदशास्त्रस्य अवकाशः न भविष्यति पदशास्त्रं पदे एव भवति आहवनीयशास्त्रं तावत् पदव्यतिरिक्तविषये सावकाशः तत्र पदशास्त्रं निरवकाशः तत्र निरवकाशत्व सावकाशत्वं तत्रापि भवितुम् वर्तते एवं न हिंस्यात् सर्वाभूतानि अग्निशोम्यं पशुमालभेत वैहिंसा व्यतिरिक्तविषये हिंसानिषेधशास्त्रं प्रवर्तते हिंसानिषेधशास्त्रम् अग्निशोमी हिंसा व्यतिरिक्तविषये व्यतिरिक्ते सावकाशः अग्निशोमीय पशुहिंसा तावत् हिंसाबोधकशास्त्रं वैहिंसा विषये निरवकाशः वैहिंसा विषये प्रवर्तते इदं शास्त्रम् अन्यत्र अनवकाशमिति कृत्वा इदं तु निरवकाशम् सावकाशत्व निरवकाशत्वन्यायः तत्रापि भवति परन्तु तत्र सर्वत्रापि साङ्कर्यं भवति तत्र तादृशस्थले उत्सर्गापादन्यायः सामान्यविशेषन्यायः इति अन्ये अपि न्यायाः तत्र भवन्ति असङ्कीर्णसावकाशत्वनिरवकाशत्वन्यायः कुत्र भवति चेत् यत्किञ्चित् प्राचीनम् अग्निशोमीयात् तेनोपागमेषु प्रचलति अग्निशोमीयात् यत्किञ्चित् प्राचीनं पूर्वतनं तत्र उपांशुत्वस्वरः उक्तः उपांशुत्वस्वरः उक्तः तर्हि अग्निशोमीयकरणात् प्राक् उपांशुत्वं प्राप्तं तत्र मन्त्रं प्रायणीयायां मन्त्रम् आतिथ्यायां मन्त्रतरम् आतिथ्यायाम् इति वाक्यमस्ति प्रायणीया इति काचिदिष्टि
तत्र मन्त्रस्वरः उक्तः। मन्त्रत्वं नाम उपांशत्वम्। मन्त्रतरत्वम् आतिथ्यायाम् उक्तम्। आतिथ्याय काचिदृष्टिः। आतिथ्याय दृष्टिः कुत्र कर्तव्या? सोमः क्रियते किल, सोमस्य क्रयणकाले आतिथ्येष्टिः क्रियते। सोमः अतिथिः राजा, शकटे सोमलता भवति, तस्मिन् समये आतिथ्येष्टिः कर्तव्या। तत्र मन्त्रस्वरः उक्तः। कर्मसु मन्त्रत्वं नाम ज्ञायते। कर्मसु मन्त्रत्वं, कर्मसु उपांशत्वं कथं? तत्र मन्त्रद्वारा, मन्त्रादिद्वारा उपांशत्वं मन्त्रत्वं वा कर्मसु विनियुज्यते। कर्मसु विनियुज्यते। इदं तु स्पष्टं विधिरसायनम् उक्तम्। अत्र सावकाशत्वनिरवकाशत्वन्यायः। तत्र मन्त्रं प्रायणीयायां मन्त्रतरम् आतिथ्यायाम् इत्यत्र अनवकाशत्वम् उपांशत्वविधेः। यत्किञ्चित् प्राचीनम् अग्निशोमयात् इति सावकाशः। अग्निशोमयात् प्राचीनं सर्वमपि उपांशकर्तव्यम्। उपांशकर्तव्यम् इति चेत् सर्वत्र उपांशकर्तव्यम् इत्यस्ति। मन्त्रं प्रायणीयायाम् इत्यस्ति। तर्हि कथं कर्तव्यम् इति चेत् तत्र उपांशत्वविधिः सावकाशः, मन्त्रादिस्वरविधिः निरवकाशः। मन्त्रादिस्वरविधिः निरवकाशः। अत्र तावत् सावकाशनिरवकाशन्यायेन विना अन्यः न्यायः नास्ति। अत्र पशुना यजेत छागस्य उपायामेधसा इतिवत् सामान्यविशेषन्यायः नास्ति। उत्सर्गापवादन्यायः नास्ति। उत्सर्गापवादन्यायः नास्ति। तत्र आहवनीये जुहोति, पदे जुहोति इत्यस्ति किल, तत्र तावत् कः न्यायः? सामान्यविशेषन्यायः। उत्सर्गापवादन्यायः तद्व्यतिरिक्तस्थले एव व्यतिरिक्तस्थले संकोचः। उत्सर्गापवादन्यायः तथैव न हिंस्यात् सर्वाणि भूतानि अग्निशोमयं पशुमालभेत इत्यत्रापि उत्सर्गापवादन्यायः भवति। अत्र तु तथा किमपि नास्ति। अत्र तथा नास्ति। उत्सर्गापवादन्यायः नास्ति। सामान्यविशेषन्यायोऽपि नास्ति। मन्त्रं प्रायणीयायां मन्त्रतरम् आतिथ्यायाम् इत्यत्र यथा पशुना यजेत छागस्य उपायाम् एकसः इत्यत्र सामान्यविशेषन्यायः तथा च नास्ति। तथा नास्ति। अयोः सामान्यविशेषभावः नास्ति। सामान्यविशेषभावः नास्ति। तथैव उत्सर्गापवादन्यायः अपि न प्रचलति अत्र। तद्भिन्नत्वं किमपि नास्ति किल अत्र। तद्भिन्नत्वं किञ्चित् प्राचीनम् अग्निशोमयात् तेनोपांशत्वं प्रचलति। अग्निशोमयात् प्राचीनभावे उपांशत्वं प्राप्तम्। सर्वत्र प्राप्तं मन्त्रं प्रायणीयायाम् इति विधिबलात् तत्र तिष्ठति।
अत्र सामान्यविशेषन्यायः नास्ति तावदेव। किं प्रायणीयवेष्टिः उपांशु कर्तव्या, आतिथ्येष्टिः उपांशतरं कर्तव्या, तावदेव। ज्ञातं वा? अत्र सामान्यविशेषन्यायः नास्ति। भवता वक्तुं शक्यते अग्निशोमीय पदार्थात् प्राचीनं सर्वं कर्म उपांशकर्तव्यम् इत्युक्त्वा तत्र अत्रैव यदि पर्यवसानं भवति तर्हि सामान्यविशेषन्यायः किल इति तथा वक्तुं न शक्यते किल। पशुत्वं सामान्यधर्मः, छादत्वं विशेषधर्मः इतिवत् अत्र नास्ति किञ्चित्, अत्र किमपि नास्ति। पूर्वत्वमपि सामान्यधर्मो वा? तथा किमपि नास्ति। तदिदम् आशङ्कते स्मृत्यवकाशदोषप्रसङ्गी चेत् न अन्यस्मृत्यवकाशदोषप्रसङ्गा इति। अन्या हि मन्वादिस्मृतयः ब्रह्मैककारणतां वदन्ति यथा मनुः। यथा मनुः आसीदिदं तमोभूतम् इत्यारभ्य ततस्वयंभूर्भगवान् अव्यक्तः व्यञ्जयन् इदं। स्वयंभूः भगवान् अव्यक्तः, सः अव्यक्तः आसीत्। अव्यक्तः नाम नामरूपविभाग आरभ्य चेतनाचेतनविशिष्टः। इदं व्यञ्जयन् महाभूतादिवृत्त ओजा प्रादुः आसीत् तमोनुदः। प्रादुरासीत् तमोनुदः। तमोनुदः नाम तत्र तमसा नोदनं यस्य अथवा तमः नोदयति तमोनुदः। नुदः इति अप्रत्ययः। भवति चेत् नुदः इति भवति, पितुः भवति चेत् पुल्लिङ्गशब्दः एव भवति। गोभिभ्याय शरीरात् स्वात् सुसृक्षुः विविधा प्रजाः अप एव ससर्जादौ तातुमिति अपास्यत्। अस्य मनुस्मृतिश्लोकस्य विवरणं शुभप्रकाशिकायाम् अन्यथा कृतमस्ति। स्वयंभूशब्दः नारायणविषयः। ततः स्वयंभूर्भगवान् अव्यक्तः इत्यस्ति किल। महाभूतानि महाभूतादिवृत्तौजाः व्यष्टिकारणानि पृथिव्यादीनि महाभूतानि। आदिपदेन तत्कारणभूत महदहंकारो गृह्येते। तेषु प्रवृत्त संकल्प ज्ञानरूप तेजाः महाभूतादिवृत्तौजाः। महाभूतादिषु प्रवृत्त संकल्पादिमां संकल्प ज्ञानादि रूप तेजो विशिष्टः अव्यक्तः प्रादुरासीत्। हर्षाद्यजन्तत्वात् पुल्लिङ्गता। अव्यक्तः नाम पूर्वोक्तरीत्या तमोवस्था विशिष्टः। अत्र अक्षरावस्थापि अर्थसिद्धा इत्युक्तम्। महान् अव्यक्ते लीयते, अव्यक्तम् अक्षरे लीयते, अक्षरं तमसि लीयते इति क्रमः। पूर्वम् अविभक्ततमश्शरीरको भगवान् व्यष्टिहेतुभूत तन्मात्र अहङ्कारसृष्ट्यर्थं संकल्पात् विभक्ततमश्शरीरकः अव्यक्तावस्थ प्रकृतिशरीरकः अभूदित्यर्थः। महाभूतादिवृत्तौजाः अव्यक्तः इदं व्यञ्जयन् प्रादुरासीत्। तमोनुदः नाम तमोनुदः इति इदं व्यञ्जयन् व्यञ्जयितुं व्यक्तिरूपकार्यजातं व्यञ्जयितुम् इत्यर्थः कृतः। व्यञ्जयितुं तमोनुदः इत्यस्य विवरणं किं कृतम् अत्र। तमोनुदः इत्यस्यापि तमश्शरीरकः इति व्याख्यानं कृतम्।
तमोनुदः तमः नोदयति इति मया उक्तं किल तथा अत्र नोक्तः तमोनुदः तमश्शरीरकः तमोनुदः पुनः अहं वदामि तस्य श्लोकस्य अर्थं ततः स्वयंभूः भगवान् स्वयंभूः नारायणः भगवान् महाभूतादिवृत्तौजाः महाभूत अहंकार महदादि वृत्त ओजाः तेषु प्रवृत्त संकल्पादि तेजो विशिष्टस्तन् अव्यक्तः तमोनुदः अव्यक्तावस्था विशिष्टः तमोनुदः तमोवस्था विशिष्टः तत्र अक्षरावस्थापि उपलक्षिता भवति इदं व्यञ्जयन् इदं व्यक्तिपदार्थजातं व्यञ्जयितुं प्रादुरासीत् इति अर्थवर्णनं कृतमस्ति पूर्वोक्त अर्थवर्णनादिकं त्यज्यताम् सोऽभिध्याय शरीरात् स्वात् सुसुक्षुः विविधाः प्रजाः इत्यस्ति किल तस्य अर्थवर्णनं पूर्वमेव कृतं भगवद्गीतासु च अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति महाभारते कुतः सृष्टमिदं सर्वं जगत् स्थावरजङ्गमम् प्रलये च कम् अभ्येति तन्मे ब्रूहि पितामह इति पृष्टम् केन धर्मपुत्रेण पृष्टम् तत्र आह नारायणो जगन्मूर्तिः अनन्तात्मा सनातनः स एव जगत्कारणम् इति भीष्मः वदति नारायणो जगन्मूर्तिः अनन्तात्मा सनातनः अनन्तात्मनः अनन्तपदार्थेषु आत्मतया अवस्थितः तथा तस्मात् अव्यक्तम् उत्पन्नं त्रिगुणसप्तमा तस्मात् अव्यक्तम् उत्पन्नं त्रिगुणम् अव्यक्तम् उत्पन्नं वर्तते त्रिगुणम् अव्यक्तम् उत्पन्नं द्वितीयसप्तमा अव्यक्तं पुरुषे ब्रह्मन् निष्क्रिये सम्प्रलीयते इदम् अव्यक्तं पुरुषे सम्प्रलीयते ब्रह्मन् पुरुषे ब्रह्मन् न ब्रह्मणि हे ब्रह्मन् इति सम्बोधनं मास्तु ब्रह्मणि इत्यर्थे भवति ब्रह्मणि पुरुषे निष्क्रिये सम्प्रलीयते आह च भगवान् पराशरः विष्णौ सकाशादुद्भूतं जगत् तत्रैव च स्थितं स्थिति संयमकर्तासौ संयमो नाम प्रलयः जगतोऽस्य जगतः स्थितिसंयमकर्तासौ आस्ते जगतः स्थितिसंयमकर्तासौ जगच्चसः स एव जगत् ज्योतिषि विष्णुः इत्युक्तं किल तद्वत् आह च आपस्तम्भाः पूः प्राणिनः सर्व एव गुहाशयस्य अहन्यमानस्य विकल्मषस्य पूः प्राणिनः पूः स्त्री पुरी नगरीयो वा पत्तरं प्रभेदनम् अमरकोशः पूः स्त्रीलिङ्गे पूः नाम पुरं प्राणिनः सर्व एव गुहाशयस्य अहन्यमानस्य विकल्मषस्य भगवतः सर्वे एव प्राणिनः पुरं भवन्ति इत्यारभ्य तस्मात् काया प्रभवन्ति सर्वे समूलं शाश्वतिकः सनित्यः तस्मात् कायाः प्रभवन्ति कायाः प्रभवन्ति अस्ति किल तस्मात् कायाः प्रभवन्ति नाम कायशब्देन शरीरमुच्यते शरीराणि सर्वाणि तस्मात् प्रभवन्ति सः मूलं भवति सः शाश्वतिकः नित्यः इति यदि कपिलस्मृत्या वेदान्तवाक्यार्थं व्यवस्था स्यात् तदा एतासां सर्वासां स्मृतीनाम् अनवकाशत्वरूपः महान् दोषः प्रसज्येत
कपिलस्मृत्या वेदान्तवाक्यार्थ व्यवस्था कपिलस्मृत्या वेदान्तवाक्यार्थ व्यवस्था यदि स्यात् तर्हि एतासां सर्वासां स्मृतीनाम् अनवकाशत्वं भविष्यति। तत्र पूर्वपक्षिणा उक्तम् एतासां स्मृतीनां धर्मप्रतिपादन विषये सावकाशत्वं भवितुमर्हति किल इति चेत् अयमर्थः इत्यनेन समाधानम् उच्यते। यद्यपि वेदान्तवाक्यानाम् अतिक्रान्तप्रत्यक्षादि सकलेतरप्रमाणसम्भावना भूत अर्थप्रतिपादनत्वात् तत्तदर्थवैशद्याय अल्पश्रुतानां प्रतिपत्तॄणां पाठः तदुपब्रह्मणम् अपेक्षितम्। वेदान्तवाक्यानि ब्रह्मपराणि। ब्रह्म कीदृशम्? प्रत्यक्षादिसकलेतर प्रमाण संभावना भूमिः न भवति। प्रत्यक्षादिसकलेतर प्रमाणानां तत्र विषयत्व संभावनैव नास्ति। भूमिशब्दः विषयत्वपरः। अतिक्रान्त प्रत्यक्षादिसकलेतर प्रमाण संभावना भूमिभूतः यः अर्थः भगवान् पुरुषोत्तमः तत्प्रतिपादन परत्वं वेदान्तवाक्यानां वर्तते। सकलेतर प्रमाण विषयत्व संभावना नास्ति इत्युक्तौ तादृशः अर्थः वैशद्येन ज्ञातव्यश्चेत् अल्पश्रुतैः वैशद्येन ज्ञातुं न शक्यते इति कृत्वा प्रतिपत्तॄणां तदुपब्रह्मणं तद् वेद उपब्रह्मणं तदर्थ विशदीकरणं व्यक्तीकरणम् अपेक्षितमेव। तथापि तदर्थ अनुसारिणीनाम् आप्ततमप्रणीतानां बह्वीनां स्मृतीनां तदुपब्रह्मणाय प्रवृत्तानाम् अनवकाशत्वं मम प्रसङ्क्षीत्। तदुपब्रह्मणाय प्रवृत्ताः बह्व्यः स्मृतयः आपस्तम्भ याज्ञवल्क्य मन्वादि स्मृतयः तासां सर्वासां तदुपब्रह्मणाय प्रवृत्तानाम् अनवकाशत्वं न वक्तव्यम्। तदुपब्रह्मणाय कपिलस्मृतिः प्रवृत्ता इति त्वया उच्यते। तदुपब्रह्मणाय कपिलस्मृतिः यथा प्रवृत्ता तथा अन्याः स्मृतयः बह्व्यः प्रवृत्ताः किल तासां तावत् अनवकाशत्वं न वक्तव्यम्। अतः श्रुतिविरुद्धार्थः कपिलस्मृतिः उपेक्षणीया। उपब्रह्मणं नाम चेत् पूर्वं जिज्ञासाधिकरणे उक्तमेव तद् विस्मृतं भवति इति कृत्वा उपब्रह्मणञ्च श्रुतिप्रतिपन्नार्थविशदीकरणं तच्च विरुद्धार्थया स्मृत्या न शक्यते कर्तुं। पश्यतु, श्रुतिप्रतिपन्नः कश्चन अर्थः। देवदत्तः ग्रामं गच्छति इति एकं वाक्यमस्ति। तस्य विशदीकरणं कर्तव्यमिति चेत् यज्ञदत्तः भूमौ आस्ते इति वाक्येन विशदीकरणं कथं भवति? तद्विरुद्धार्थया स्मृत्या कपिलस्मृत्या कथं विशदीकरणं कर्तुं शक्यते? यथाश्रुततया कश्चित् अर्थः प्रतिपन्नः तस्य विवरणं कर्तव्यम्। तद्विरुद्धार्थः स्मृतिः विशदीकरणं कर्तुं न शक्नोति। अयमेव हेतुः भवेत्। श्रुतिविरुद्धाया अस्ति कपिलस्मृतौ स एव हेतुः। किमर्थम् अन्यासां स्मृतीनाम् अनवकाशत्वं भविष्यति इति कृत्वा श्रुतिविरुद्धया स्मृत्या न शक्यते कर्तुमित्युक्तं किल। तत्र किं भवति? न्यायोपब्रह्मितस्मृतिः अपेक्षिता। न्याय अनुगृहीतस्मृतिः अपेक्षिता। न्यायानुगृहीतस्मृतिः इत्युक्तौ न्यायानुगृहीतस्मृतिः कपिलस्मृतिरपि
मन्वादिस्मृतिरपि तर्हि विरुद्धया इयं स्मृतिः विरुद्धा वर्तते तया कथं विशदीकरणं कर्तुं शक्यते इति पृष्टम्। भवता उच्यते तर्हि तदेव कारणं भवितुमर्हति किल अन्यासां बहूनां स्मृतीनाम् अनवकाशत्वप्रसङ्गः इति कुतः उक्तं चेत् वेदान्तवाक्यानि स्वतः अर्थनिष्ठायकानि न भवन्ति इति अनेन स्वीकृतं सिद्धान्तिना। अर्थनिष्ठये इतरसापेक्षत्वं वेदान्तवाक्यानाम् अस्ति इति स्वीकृतम्। अस्ति इति स्वीकरणे सति तदुपरि उच्यते श्रुतिविरुद्धया इत्यस्य कोऽर्थः इति ज्ञायते। पुनः वदामि विरुद्धार्थया स्मृत्या इत्यस्ति किल विरुद्धार्थया इत्यस्य कोऽर्थः श्रुतिविरुद्धार्थया इति। एवम् अर्थवर्णनं क्रियते चेत् श्रुतिविरुद्धार्थकत्वम् अस्ति तदेव अस्य उपब्रह्मणत्वं नास्ति इत्युच्यताम्। किमर्थम् अन्यासां स्मृतीनाम् अवकाशत्वप्रसङ्गः इत्युच्यते इति प्रश्नः भवति। तत्र समाधानम् एवं वक्तव्यं सूत्रकारेण अन्यस्मृति अनवकाशप्रसङ्गः इति उक्तम्। तेन किं लभ्यते इयं स्मृतिः भवतु अन्याः स्मृतयः भवन्ति ताः स्मृतयः न्यायानुगृहीताः। न्यायानुगृहीत स्मृतिसहितश्रुतिः केवल स्मृतिविरोधः नोच्यते श्रुतिविरोधः नोच्यते। इतो सरलतया वक्तव्यं चेत् बहुस्मृत्यनुगृहीत श्रुतिविरोधः वर्तते। ताश्च स्मृतयः न्यायानुगृहीताः। तदेव अत्र उच्यते उपब्रह्मणञ्च श्रुतिप्रतिपन्नार्थविशदीकरणम्। ज्ञातं वा? उपब्रह्मणञ्च श्रुतिप्रतिपन्नार्थविशदीकरणं तच्च विरुद्धार्थया स्मृत्या न शक्यते कर्तुम्। विरुद्धार्थया इत्यस्य व्याख्यानं न्यायोपब्रह्मित न्यायानुगृहीत स्मृत्यनुगृहीत श्रुतिविरुद्धार्थया। इदानीं पुनः प्रश्नः अस्याः स्मृतेः न्यायानुगृहीतत्वं नास्ति वा? अत्रापि न्यायाः गच्छन्ते साङ्ख्यस्मृतौ अपि आनुमानिकं प्रधानमेव तैरुच्यते। तर्हि कथं चेत् अन्ततो गत्वा एवमेव वक्तव्यं न्यायानुगृहीत बहुस्मृत्यनुगृहीत बहुस्मृति श्रुतिविरुद्धार्थया इत्येव वक्तव्यम्। श्रुतिविरुद्धार्थया इत्येव वक्तव्यम्। आपादप्रतीकार्थानुसारित्वं तदपि आपादप्रतीकार्थ अनुसारित्वम् इत्युच्यते चेत् ग्रन्थेन तथैव लभ्यते। श्रुतिप्रतिपन्नार्थविशदीकरणम् इत्यस्ति किल श्रुतिप्रतिपन्नार्थविशदीकरणम् इति वाक्यमात्रम् यदि परामर्श्यते तर्हि आपादप्रतीकः कश्चिदर्थः तस्य विशदीकरणं कर्तव्यं। तद्विरुद्धस्मृतिः कथं तत् कार्यं करिष्यति इत्येव लभ्यते। तर्हि अन्यस्मृत्यावकाशदोषप्रसङ्गः इति कथम् उक्तम् इति प्रश्नः भवति। तर्हि सा युक्तिर्वा इयं युक्तिर्वा इति चेत् मम तु वस्तुतः एवं भाति श्रुतप्रकाशिकायाः अनुसारोऽपि कर्तव्यः। यथा भाष्यमपि अर्थवर्णनं कर्तव्यं चेत् अत्र युक्तिद्वयम् उच्यते। सूत्रोक्तयुक्तिः काचित् बह्वीनां स्मृतीनाम् अनवकाशत्वप्रसङ्गः इति। द्वितीया युक्तिः का इति चेत् श्रुतिप्रतिपन्नार्थविशदीकरणम् एव उपब्रह्मणं तदत्र न क्रियते।
इति द्वितीया युक्तिः। तर्हि सुतप्रकाशिकायां न्यायानुगुण स्मृति अनुगृहीत श्रुति विरुद्धार्थया इत्युक्तम्। इति अस्ति। सुतप्रकाशिकायां तथा अस्ति। तर्हि कोऽर्थः इति चेत् सुतप्रकाशिकायाम् एवम् उक्तमस्ति अनेकाः स्मृतयः तासां न्यायानुगृहीतत्वं वर्तते, न्यायानुगुणत्वं वर्तते। कपिलस्मृतेः न्यायानुगुणत्वं नास्ति, आप्ततमप्रणीतत्वम् इति एकः एव गुणः वर्तते। आप्ततमप्रणीतत्वमात्रं वर्तते, न्यायानुगृहीतत्वं नास्ति। न्यायानुगृहीताः बह्व्यः स्मृतयः, आप्ततमप्रणीतत्वमात्रविशिष्टा इयम् एका स्मृतिः, न्याय अनुगृहीता इयं स्मृतिः इति पूर्वं सुतप्रकाशिकायाम् उक्तम्। तदनुसारेण न्यायानुगुण स्मृति अनुगृहीत स्मृति अनुगृहीत श्रुति विरुद्धार्थया इत्युक्तम्। ज्ञायते वा? न्यायानुगृहीतत्वं कपिलस्मृतेः कुतः नास्ति इति अत्र नोच्यते। एतद् वाक्ये पूर्वमेव उक्तमस्ति। न्यायानुगृहीतत्वं कुतः नास्ति, अस्मिन् ग्रन्थे कुत्र उक्तम् इति प्रश्ने तत्र बह्व्यः स्मृतयः ब्रह्मकारणत्वं वदन्ति। तत्र ब्रह्मकारणत्वपरतयैव ताः स्मृतयः नेतव्याः इत्यत्र न्यायानुग्रहः वर्तते। न्यायो नाम वाक्यार्थ निर्णय औपयिकन्यायः। पौर्वापर्यपरामर्शः प्रकरणपरामर्शः इत्यादिकमस्ति किल। तादृशन्यायोपेताः अन्याः स्मृतयः। अस्य तावत् सांख्यशास्त्रस्य तादृशन्यायानुग्रहः नास्ति, यतः अत्र किमपि प्रकरणं नास्ति, पौर्वापर्यपरामर्शः कर्तुं न शक्यते। सांख्यस्मृतौ पुरुषाधिष्ठितप्रधानकारणकत्वं यद्यपि उक्तं जगतः, तथापि न्यायोपब्रह्मितत्वं नास्ति। पौर्वापर्यपरामर्शः प्रकरणपरामर्शः अनन्तरं वाक्यार्थनिर्णये उपक्रमोपसंहारौ तत्र तात्पर्यलिङ्गानि तत्र बहूनि सन्ति। प्रकरणं संयोगः विप्रकर्षः इत्यादिकमस्ति। एतत् सर्वं तात्पर्यलिङ्गाः कानि, तानि सर्वाणि अत्र न भवन्ति इति आशयः। इतः परं पूर्वपक्षिणा उक्तस्य समाधानं वदति प्राचीनभागौ उदित धर्मांशविशदीकरणेन सावकाशत्वम् इत्युक्तम्। तत्र वदति इति यदुक्तं तस्य खण्डनं करोति। भोः, मन्वादिस्मृतीनां प्राचीनभागोदित धर्मांशविशदीकरणेन सावकाशत्वम् इति न वक्तव्यम्। कुतः? एते धर्माः परमपुरुष आराधनत्वेन उच्यन्ते मन्वादिस्मृतौ। आराध्यभूत परमपुरुषप्रतिपादन अभावे तद् आराधनभूतधर्मप्रतिपादनं कथं सम्भवति? अयम् आशयः धर्मप्रतिपादने सावकाशत्वम् इत्यस्य कोऽर्थः वस्तुतः धर्मप्रतिपादनम् इत्यर्थः। यथावत् धर्मप्रतिपादनं
परमपुरुष आराधनत्ववेषेण धर्मस्य प्रतिपादनं तर्हि परमपुरुषप्रतिपादनं यदि न भवति मन्वादिस्मृतौ तर्हि यथावत् धर्मप्रतिपादने सावकाशत्वमिति भवतां कथमेव अयुक्तम् तदेव परमपुरुष आराधनरूपता सर्वेषां कर्मणां स्मर्यते यतः प्रवृत्तिर्भूतानां येन सर्वमिदं जगत् येन सर्वमिदं ततं नाम व्याप्तं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः ध्यायेन्नारायणं देवं स्नानादिषु च कर्मसु ब्रह्मलोकम् अवाप्नोति यचेह वर्तते पुनः यैः स्वकर्मपरैर्नाथ नरैराधा आराधितो भवान् चेतरन्त्यखिलामेतां मायाम् आत्मविभुक्तये इति न च ऐहिक आमुष्मिक सांसारिक फलसाधन कर्म प्रतिपादनेन एतासां सावकाशत्वम् इति ग्रन्थः तत्र यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः इति गीतावाक्यम् इदं तु स्पष्टार्थकं वर्तते ध्यायेत् नारायणं देवं स्नानादिषु च कर्मसु ब्रह्मलोकम् अवाप्नोति न च इह आवर्तते पुनः दक्षस्मृतिः इत्युक्तम् यैः स्वकर्मपरैर्नाथ नरैः आराधितो भवान् यैः नरैः आराधितो भवान् ते तरन्ति अखिलामेतां मायाम् आत्मविमुक्तये इति न च ऐहिक आमुष्मिक सांसारिक फलसाधन कर्म प्रतिपादनेन एतासां सावकाशत्वम् एताः स्मृतयः ऐहिक आमुष्मिक सांसारिक फलसाधनभूत ऐहिकफलम् आमुष्मिकफलम् उभयमपि सांसारिकफलम् तत्साधनभूत कर्म प्रतिपादनेन एतासां सावकाशत्वमिति वदामः इति चेत् तथा वक्तुं न शक्यते तेषामपि परमपुरुष आराधनत्वमेव स्वरूपम् तेषामपि परमपुरुष आराधनत्वमेव स्वरूपम् येऽपि अन्यदेवता भक्ताः यजन्ते श्रद्धया अन्विताः तेऽपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च प्रभुर्नाम फलदायी प्रभुः फलदायी भोक्ता नाम तत्र किं भवति त्यज्यमानद्रव्यस्वीकर्ता भोक्ता प्रभुर्नाम फलदायी न तु माम् अभिजानन्ति तत्त्वेन ते मां नाभिजानन्ति अतः च्यवन्ति कश्चित् इन्द्रादिदेवताम् उद्दिश्य इष्टिं करोति तत्त्वेन इन्द्रादिदेवतान्तर्यामि परमात्मा फलं ददाति इति अयं न जानाति चेत् तस्य किं भविष्यति इष्टेः यत् फलं भविष्यति पुनः संसारः एव भविष्यति यस्तावत् जनः इदं सर्वं परमपुरुष आराधनवेषं परमपुरुष आराधनस्वरूपम् इति ज्ञात्वा प्रवर्तते तस्य तु किं भविष्यति तस्य मोक्षः भविष्यति अत एव मया पूर्वं भवतां समीपे उक्तं यस्तु परमपुरुष आराधनत्वं सर्वेषां कर्मणां जानाति सः एतानि कर्माणि फलार्थं न करोत्येव कुत्रचित् आचार्यैः तथा लिखितमस्ति आचार्यैः कश्चित् ज्योतिष्ठोमादि कर्माणि परमपुरुष आराधनार्थानि इति सम्यक् जानाति चेत् सः स्वर्गार्थं करोति वा न करोत्येव सः किं करिष्यति उपासन अङ्गतया अनुतिष्ठेत् यज्ञैस्त्वं युज्यसे नित्यं सर्वदेवमय अच्युत हव्य कव्य भुग् एकत्वं पितृदेव स्वरूप धृक् तत्र हव्यं तावत् देवतानां विषये कव्यं पितॄणां विषये एतदेव हव्य कव्य भुक् एकः त्वं पितृदेवस्वरूप पितृ अन्तर्यामी भूत्वा
पितृणाम् अन्तर्यामी भूत्वा त्वं किं करोषि कव्यं भुङ्क्षे तथैव देवान्तर्यामी भूत्वा हव्यं स्वीकरोषि एतावता किम् उक्तम् मन्वादिस्मृतिः धर्मप्रतिपादनपरा इति भवता उक्तं किल परमपुरुषाराधनत्वेनैव धर्म प्रतिपादनपरा इति कृत्वा धर्मप्रतिपादने परमपुरुषस्वरूपमपि प्रतिपादनीयं वर्तते इति कृत्वा परमपुरुषप्रतिपादनपरत्वं तत्र अस्ति। यदि धर्मप्रतिपादनपरत्वं तासां स्मृतीनाम् उच्यते तदा परमपुरुषप्रतिपादनपरत्वमपि वक्तव्यमेव इति सारम्। अतः अत्र सावकाशत्वम् अत्र निरवकाशत्वम् इति न वक्तव्यम्। ऋषिं प्रसूतं कपिलम् इति आप्ततमतया संकीर्तनं वर्तते इति उक्तं किल तत्र उच्यते बृहस्पतिः सर्व ग्रन्थेषु श्रुतिस्मृतिषु सर्वेषाम् अतिशयित ज्ञानानां निदर्शनत्वेन संकीर्त्यते। अतः तत्प्रणीतेन लोकायतशास्त्रेण श्रुत्यर्थव्यवस्थापनं कर्तुं शक्यते वा? प्राज्ञानां प्रथमेनैव गुरुणा हि स्वयं पुरा लोकायतमतं प्रोक्तं लोकविप्लवकारणम् आचार्यैः न्यायपरिशुद्धौ उक्तं। प्राज्ञानां प्रथमेनैव गुरुणा हि स्वयं पुरा लोकायतमतं प्रोक्तं लोकविप्लवकारणम् इति। अत्र शान्तिमतेपि ईश्वरः न निराकृतः किल? निराकृतः ईश्वरः नोक्तः निमित्तत्वेन स्वीकृतः एव निरीश्वरसाङ्ख्यविषये कपिलस्य स्वयोगमहिम्ना वस्तु याथात्म्य उपलब्धेः तत्स्मृत्यनुसारेण वेदान्तार्थो व्यवस्थापितव्यः। कपिलस्य स्वयोगमहिम्ना वेदान्तार्थः उपलब्धः नाम वस्तु याथात्म्यं वेदान्तार्थः। वेदान्तस्य अर्थः वस्तु याथात्म्यं। वस्तु याथात्म्यं कपिलस्य स्वयोगमहिम्ना उपलब्धम् अस्ति। अतः उपलब्धिपूर्वकं तदेव आप्तत्वम्। आप्तत्वं नाम साक्षात्कृतधर्मत्वं। साक्षात्कृतधर्मत्वं नाम साक्षात्कारेण यः उपदेष्टा सः आप्तः इति न्यायभाष्ये उक्तम्। तत्प्रयुक्तः उपदेष्टा इत्युक्तम्। साक्षात्कारेण यः उपदेष्टा वर्तते सः आप्तः। अयं तु उपलब्धवान् स्वयोगमहिम्ना। अतः तदनुसारेण तत्स्मृत्यनुसारेण वेदान्तार्थ व्यवस्था कर्तव्या इति चेत् तत्र व्याख्यानं कृतमस्ति श्रुतप्रकाशिकायां मन्वादीनां धर्मप्रवर्तनपरत्वात् अन्यपरत्वं भवति। अतः योगावसरः नास्ति। कपिलस्तु धर्मपरः नास्ति, धर्मप्रतिपादनपरः नास्ति। अतः सः तत्त्वमात्रप्रतिपादनपरः इति कृत्वा तस्य योगावसरः अस्ति। योगेन वस्तुतत्त्वं तेन साक्षात्कृतं चेत् अतः उत्तरं पठति इतरेषाञ्च अनुपलब्धेः इति। कपिलस्य स्वस्मृतिप्रकारेण उपलब्धिः यदि अस्ति सा उपलब्धिः बहूनां स्मर्तॄणां तत्त्वोपलब्धि विरुद्धा इति कृत्वा भ्रान्तिः इति व्याख्यानम्। इतरेषां मन्वादीनां बहूनां स्वयोगमहिमसाक्षात्कृत याथात्म्यानां निखिल जगद्भेषजभूत स्ववाक्यतया यद्वैकिञ्च मनोरवतत् तद्भेषजम् इति श्रुतिप्रसिद्धानां कपिलदृष्टप्रकारेण तत्त्व अनुपलब्धे इतरेषां च तत्त्व अनुपलब्धे च शब्दः तु शब्दार्थे
चोदिता शंका निवृत्त्यर्थः इतरेषां मन्वादीनां बहूनां स्वयोग महिम साक्षात्कृत परावरतत्व याथात्म्यानां तेऽपि योगमहिम्ना परावरतत्व साक्षात्कारं कृतवन्तः। अपि च यद्वै किञ्च मनुः अवदत् तद्भेषजम् इति तैत्तिरीयशाखा वदति। तत्र मनुशब्दः मन्त्रपरः। यद्वै किञ्च मनुः अवदत् तत् भेषजम् इति कथितमस्ति। तेन किं ज्ञायते? मन्त्रस्य वैशिष्ट्यं ज्ञायते इति केचित् वदेयुः। तथापि परप्रकरणस्थस्यापि अर्थवर्णनम् अन्यस्मिन् विषये वर्णनं तावत् शास्त्रकारसिद्धमेव वर्तते, मीमांसा न्यायसिद्धमेव वर्तते। अर्थवादप्रकरणे कथितमेव विषयं विधेयतया अन्यस्मिन् अर्थे नयन्ति। अतः अत्र मनुशब्दः ऋषिपरतयापि योजयितुं शक्यते। यद्वै किञ्च न मनुरवदत् यद्वै किञ्च मनुरवदत् यद्वै किञ्चन नास्ति। यद्वै किञ्च मनुरवदत् तद्भेद किञ्चन इत्यस्य वा? यद्वै किञ्च मनुरवदत् न नास्ति यद्वै किञ्च मनुरवदत् तद्भेषजम् इति श्रुतिप्रसिद्धाः ते। कुतः? निखिलजगद्भेषजभूतस्ववाक्यतया निखिलजगतां भेषजभूतं मनोः वाक्यं। तादृशः मनुः तादृशानां मन्वादीनां तत्त्वेन श्रुतिप्रसिद्धानां मन्वादीनां कपिलदृष्टप्रकारेण तत्त्व अनुपलब्धेः श्रुतिविरुद्धा कपिलोपलब्धिः भ्रान्तिमूला इति। श्रुतिविरुद्धा कपिलोपलब्धिः भ्रान्तिमूला। कपिलोपलब्धिः भ्रान्तिमूला नाम अत्र भ्रान्तिशब्दस्य दोषः इत्यर्थः, दोषमूला इत्यर्थः। नाम भ्रान्तिः। भ्रान्तिमूला इत्युक्ते कपिलोपलब्धिः भ्रान्तिमूला इत्यस्य किल तत्र भ्रान्तिशब्दस्य दोषः इत्यर्थः, दोषमूला इति न तया यथोक्तः वेदान्तार्थः चालयितुं शक्यः। यथोक्तः वेदान्तार्थः चालयितुं न शक्यः इति। तत्र पूर्वपक्षिणा उक्तम् अन्यपरत्वमस्ति धर्मप्रतिपादनपरार्थे मन्वादयः योगावसरः तेषां नास्ति। तत्र उच्यते परमपुरुषाराधनभूत धर्मप्रतिपादनपराः ते। तत्र योगम् अनभिसंहितफलधर्मानुष्ठानं योगस्य अङ्गमिति कृत्वा अनभिसंहितफलधर्मानुष्ठानं प्रतिपादयन्ति मन्वास्मृतया। तानि च अनुष्ठानानि योगं प्रति अङ्गानि। एवञ्च योगे तेषाम् अत्यन्तम् अवसरः वर्तते। एतत् प्रतिपादनपराः ते स्वयं योगं कुर्वन्त्येव इति समाधानम्। एतेन योगप्रत्युक्तः इति। एतेन कपिलस्मृतिनिराकरणेन योगस्मृतिरपि प्रत्युक्ता। स्वयमेव तत्र सङ्गतिं प्रतिपादयति ग्रन्थकारः। निराकरणं केवलं यत्र विरोधः तत्रैव, अन्यत्र तु अङ्गीक्रियते। कुत्र? इतरांशेषु कपिलस्मृत्यादि अथवा सर्वांशेषु निराकरणं तत्त्वविषये तत्र कपिलस्मृत्यनुसारेण जगत्कारणत्वं व्यवस्था कर्तव्या इति पूर्वपक्षः। तत्तु निराक्रियते किल। कपिलस्मृत्यनुसारि जगत्कारणत्वं नाङ्गीक्रियते किल, तावदेव। इतरेषां विषये इति तावत् उत्पत्तिसम्भवादिकरणं भवति किल, तत्र उच्यते। तत्र पश्यामः द्वितीयपादान्ते उत्पत्तिसम्भवादिकरणे पाञ्चरात्रसाङ्ख्यादीनां
कथं स्थितिः इति स्वयं भाष्यकारः वक्ष्यति। तत्र पश्यामः। एतेन योगः प्रत्युक्तः एतद् योगस्मृतिः अपि प्रत्युक्ता भवति इत्युक्तम्। अत्र अधिका शङ्का वक्तव्या किल। अतएव प्राणः इत्यत्र सर्वेषां प्राणाधीनजीवत्वात् इति अधिका शङ्का उक्ता। तद्वत् अत्रापि अधिका शङ्का का इति चेत् योगस्मृतौ ईश्वरः स्वीकृतः, कपिलस्मृतौ ईश्वरः न स्वीकृतः, ईश्वरः स्वीकृतः। मोक्षसाधनत्वेन वेदान्तविहितयोगः अत्र उक्तः वर्तते। मोक्षसाधनत्वेन वेदान्तविहितयोगः अत्र उक्तः। वक्ता हिरण्यगर्भः सर्ववेदान्तप्रवर्तने अधिगतः। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै। अनन्तरं ब्रह्मदेवम् आत्मविधिप्रभावम् मुमुक्षुर्वै शरणमहं प्रपद्ये। तृतीयपादकः। तत्र यो ब्रह्माणं विदधाति इत्यत्र यः ब्रह्माणं विदधाति सृष्टवान् यो वै वेदांश्च प्रहिणोति तस्मै। वेदांश्च प्रहिणोति, अतएव प्रहितम् इति कश्चित् प्रयोगः वर्तते। प्रहिणोति इत्यत्र प्रहिणोति ददाति इत्यर्थे। प्रहिणोति इति प्रेषयति इत्यर्थे भवति। प्रहिणोति प्रेषयति ददाति इत्यर्थे भवति। सर्ववेदान्तप्रवर्तने सः अधिकृतः। एवञ्च तत्स्मृत्या वेदान्त ब्रह्मणं न्यायीयम् इति अधिका शङ्का। परिहारस्तु अब्रह्मात्मकप्रधानकारणवादः तेन स्वीकृतः। निमित्तकारणमात्र ईश्वरः तेन अङ्गीकृतः। अपि च ध्यानात्मकः योगः ध्येयैकनिरूपणीयः। ध्यानात्मकः योगः ध्येयैकनिरूपणीयः। ध्येयः आत्मा ईश्वरश्च। तयोः ब्रह्मात्मकत्व जगदुपादानतादि सर्वकल्याणगुणात्मकत्व ग्रहेण अवैदिकत्वादि। ध्येयभूतं किं? ध्येयभूतम् ईश्वरस्वरूपम् आत्मस्वरूपम्। तत्र ध्येयभूतयोः आत्मेश्वरयोः ब्रह्मात्मकत्व जगदुपादानतादि आत्मनः ब्रह्मात्मकत्वं नोक्तम्। ईश्वरस्य जगदुपादानतादि कल्याणगुणात्मकत्वं नोक्तम् इति कृत्वा अवैदिकत्वं जातम्। वेदे यथा उक्तं तथा ध्येयम्। ब्रह्मात्मकत्वेन आत्मा ध्येयः। अहं ब्रह्मास्मि। ब्रह्मात्मकत्वेन आत्मध्यानं कर्तव्यम्। जगत्कारण जगदुपादानत्वादि सकलकल्याणगुणविशिष्टतया ईश्वरो ध्येयः। अतः हिरण्यगर्भः यद्यपि प्रवर्तकः तथापि इदम् अवैदिकं जातम्। ग्रहेण योगस्य अवैदिकत्वादित्युक्तम्। अयं योगः ध्यानात्मकः, अयं योगः हिरण्यगर्भप्रवर्तितः योगः अवैदिकः, वेदोक्तः नास्ति। ध्यानात्मकः इत्यत्र ध्यानस्वरूपः, ध्यान अपरपर्यायः। किमर्थं ध्यानात्मकस्य योगस्य इत्युक्तं? योगो नाम प्राणायामादिकमिति न चिन्तनीयं। ध्यानपर्यन्तं योगः वर्तते किल। ध्यानं नाम ध्येयनिरूपणीयं किल। ध्येयं वस्तु यथावत् ध्येयं किल, तथा न यदि ध्येयं भवति योगः अवैदिको भवति। हिरण्यगर्भोऽपि क्षेत्रज्ञः, तस्यापि कदाचित् रजस्तमो विभवः सम्भवति। ब्रह्मस्तम्भपर्यन्तः जगदन्तर्व्यवस्थितः प्राणिनः कर्मजनित संस्कारवशवर्तिनः इत्यस्ति किल।
योगस्मृतिरपि तत्प्रणीत रजस्तमो मूल पुराणवत् भ्रान्तिमूला इति न तया वेदोपब्रह्मणं न्याय्यम् तत्प्रणीत रजस्तमो मूल पुराणवत् अयं हिरण्यगर्भः रजस्तमो मूल पुराणं प्रणीतवान् हिरण्यगर्भ प्रवर्तित पुराणं किमस्ति पुराणी तर्हि व्यासः पुराणं ब्रह्मणां एवञ्च योगस्मृति अनुसारेण वेदान्तार्थनिश्चयः न कर्तव्यः अत्रापि भ्रान्तिमूला अस्ति किल दोषमूला इति अर्थवर्णनमेव युक्तमिति भाति वस्तुतः अन्यथा तस्य यत् शब्दरचनार्थं हेतुभूतं ज्ञानं तद् ज्ञानं भ्रान्तिरूपम् इति अर्थवर्णनं क्रियते चेत् स्मृतिः भ्रान्तिमूला इति वक्तुं शक्यते परन्तु कपिलोपलब्धिः भ्रान्तिमूला इति दोषमूला इत्येव अर्थवर्णनं कर्तव्यम् अत्र कदाचित् रजस्तमोऽपि भवात् इत्यत्र कदाचित् ताभ्यामभिभवात् राजसपुराणं ताभ्यां राजसपुराणानि सन्ति तामसपुराणानि भवन्ति किल ताभ्याम् अभिभवः भवति रजस्तमो विभवात् ताभ्यां सत्त्वस्य अभिभवः हिरण्यगर्भस्य अभिभवः नाम सत्त्वद्वारा एव अभिभवः सत्त्वमभिभूतं भवति चेत् हिरण्यगर्भस्यापि अभिभूतत्वं न विलक्षणत्वात् अस्य तथात्वं च शब्दात् इति इदम् अधिकरणम् एवं संगतिविशिष्टं वर्तते मन्वादिस्मृतिभिः उपब्रह्मणं कार्यम् इत्युक्तम् मन्वादिस्मृतयः तर्कविरुद्धाः सांख्यस्मृतिस्तु तर्क अनुगृहीता अतः तया उपब्रह्मणं कार्यम् इति तत्र किमुक्तं मन्वादिस्मृतीनां तर्क अनुगृहीतत्वम् अस्ति सांख्यस्मृतेः तर्क अनुगृहीतत्वं नास्ति इत्युक्त्वा ग्रन्थः योजितः इदानीं पृच्छति विपरीतं कुतः नास्ति सांख्यस्मृतिः तर्कानुगृहीता मन्वादिस्मृतिः तर्कानुगृहीता अतः सांख्यस्मृत्यैव निरूपणं कार्यम् इति पुनः सांख्यः प्रत्युपतिष्ठते पुनरपि स्मृतिविरोधवादी तर्कम् अवलम्बमानः प्रत्युपतिष्ठते स्मृतिविरोधवादी स्मृतिविरोधवादी नाम स्मृत्या विरोधं वदति स्मृत्या विरोधं यः वदति सः स्मृतिविरोधवादी सांख्यस्मृतिनिराकरणेन ब्रह्मणः जगतः ब्रह्मकार्यत्वं भवता उक्तमस्ति तत् नोपद्यते विलक्षणयोः कार्यकारणभावः न सम्भवति विलक्षणयोः कार्यकारणभावः न सम्भवति प्रत्यक्षादिभिः अचेतनत्वेन अशुद्धत्वेन अनीश्वरत्वेन दुःखात्मकत्वेन उपलब्धं जगत् भगवान् कीदृशः सर्वज्ञः सर्वेश्वरः अतएव अचेतनभिन्नः जगत् अशुद्धं
सः हेयप्रतनीकः जगत् अनीश्वरं सः सर्वेश्वरः जगत् दुःखात्मकं सः आनन्दैकतानः ज्ञायते वा तस्मात् ब्रह्मणः विलक्षणत्वात् तस्मात् ब्रह्मणः जगतः विलक्षणत्वं दृश्यते न केवलं प्रत्यक्षादिभिरेव जगतः वैलक्षण्योपलभ्यते शब्दाच्च तथात्वं न विलक्षणत्वात् अस्य जगतः ब्रह्मणो विलक्षणत्वात् न इति तु खण्डनपरग्रन्थः तत्र न इति एकत्र उक्तमस्ति प्रतन्दन विद्या न भक्तुरात्मोपदेशात् न इति पूर्वेण अन्वयति पूर्वोक्तं न वक्तुः आत्मोपदेशात् वक्तुः आत्मोपदेशात् इति तत्र अर्थवर्णनं तद्वत् अत्रापि न विलक्षणत्वात् इत्यत्र अस्य विलक्षणत्वात् न ब्रह्मकार्यत्वम् अस्य विलक्षणत्वात् न ब्रह्मकार्यत्वम् तथात्वञ्च विलक्षणत्वञ्च शब्दाच्च अवगम्यते तथात्वञ्च शब्दाच्च तथात्वम् अवगम्यते विज्ञानञ्च अविज्ञानञ्च एवमेव एताः भूतमात्राः प्रज्ञामात्रासु अर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः पश्यन्तु कथं जगतः ब्रह्मणश्च भेदः उच्यते विज्ञानञ्च अविज्ञानञ्च चेतनाचेतनयोः भेदः भूतमात्राः प्रज्ञामात्राः समाने वृक्षे पुरुषो निमग्नः अनीशया शोचति मुह्यमानः अनीशश्चात्मा बध्यते भोक्तृभावात् अनीशया भोग्यभूतया प्रकृत्या शोचति मुह्यमानः इत्युक्तं किल तत्र जीव परमात्मनोः वैलक्षण्यम् उक्तम् अनीशया अनीशश्चात्मा बध्यते भोक्तृभावात् इत्यादिभिः किं ज्ञायते जीव अचेतनयोः परस्परं वैलक्षण्यं तयोः ब्रह्मणः वैलक्षण्यं सर्वं ज्ञायते कार्यस्य हि जगतः अचेतनदुःखित्वादयः निर्दिश्यन्ते पश्यन्तु अनीशश्चात्मा बध्यते भोक्तृभावात् कार्यम् अचेतनं वर्तते कार्यं दुःखी भवति कार्यं द्विविधं संसारी चेत् दुःखी अचेतनं चेत् अचेतनत्वं वर्तते यद्धि यत् कार्यं तस्मात् अविलक्षणं दृष्टं यथा मृत्सुवर्णादिकार्यं घटरुचकादि मृदः कार्यं घटः यद्धि यत् कार्यं घटः मृदः कार्यं तस्मात् अविलक्षणं भवति रुचकं सुवर्णस्य कार्यं तस्मात् अविलक्षणं भवति अतः ब्रह्मविलक्षणस्य अस्य जगतः तत्कार्यत्वं न सम्भवति परन्तु ब्रह्मविलक्षणम् इदमिति शब्दाच्च तथात्वं वैलक्षण्यं ज्ञातं वर्तते प्रत्यक्षादिभिरपि वैलक्षण्यं ज्ञातमस्ति ब्रह्मविलक्षणस्य अस्य जगतः तत्कार्यत्वं न सम्भवति इति सांख्यस्मृत्यनुसारेण कार्यसलक्षणं प्रधानमेव कारणं भवितुमर्हति सलक्षणं सजातीयं प्रधानमेव कारणं भवितुमर्हति अवश्यञ्च शास्त्रस्य अनन्यापेक्षस्य अतीन्द्रियार्थगोचरत्वेपि तर्कः अनुसरणीयः प्रत्यक्षादित्यत्रापि एकस्मिन् अंशे प्रत्यक्षात् जगतः वैलक्षण्यं ब्रह्मतः एवं प्रत्यक्षादिभिः वैलक्षण्यं इति इत्यस्य आदिशब्देन अनुमानादिकमपि सम्पूर्णांशेन केवलं अनियोग्यंशे अनियोगी तु अस्माभिः दृश्यते ब्रह्मनिरूपितं वैलक्षण्यं तु ज्ञायते अत्र शास्त्रम् अपौरुषेयं तत् प्रमाणान्तर अगोचरार्थविषयकं तत् प्रत्यक्षादिदृष्ट व्याप्तिमूलः
यः तर्कः तं कथम् अपेक्षते शास्त्रं मानान्तर अगोचरम् अर्थं प्रतिपादयति तत् शास्त्रं प्रत्यक्षादिदृष्टव्याप्तिमूलः यः तर्कः तर्केऽपि व्याप्तिः अपेक्षिता तर्कप्रकरणम् अधीतं किल तर्कप्रकरणेऽपि व्याप्तिः तर्केऽपि व्याप्तिः अपेक्षिता तर्कपञ्चाङ्गसंयुतः इत्यत्र व्याप्तिः एकमङ्गं वर्तते प्रत्यक्षादिदृष्टव्याप्तिमूलः तर्कः शास्त्रसिद्धमर्थं न गोचरयति इति कश्चित् प्रश्नः तं प्रश्नं वारयति अवश्यञ्च शास्त्रस्य अनन्यापेक्षस्य शास्त्रम् अनन्यापेक्षं मानान्तर अगोचरार्थप्रतिपादकं शास्त्रं तस्य अन्यापेक्षा नास्ति परन्तु तर्कापेक्षा अस्ति कथं सर्वेषां प्रमाणानां क्वचित् क्वचित् विषये तर्कानुगृहीतानामेव अर्थनिश्चयेत्वं प्रमाणान्तर अनपेक्षमपि शास्त्रं क्वचित् क्वचित् विषये तस्य व्याख्यानं स्वतः एव अस्पष्टे अर्थे सर्वमपि प्रमाणं तर्कम् आश्रयते प्रत्यक्षमस्ति प्रत्यक्षमपि कदाचित् तर्कम् अनुसरति परन्तु सर्वदा तर्कं प्रत्यक्षं नानुसरति प्रत्यक्षतः इन्द्रियेण अत्र भित्तिः गृह्यते तत् तर्कस्य का अपेक्षा क्वचित् विषये स्वतः अस्पष्टे विषये सर्वमपि प्रमाणं तर्कापेक्षं भवति शास्त्रमपि तथैव तर्कः नाम अर्थस्वभावविषयेण सामग्रीविषयेण वा निरूपणेन अर्थविशेषे प्रमाणं व्यवस्थापयत् तदिति कर्तव्यता रूपम् ऊहापरपर्यायं ज्ञानम् तदपेक्षा च सर्वेषां प्रमाणानां समाना शास्त्रस्य तु विशेषेण आकाङ्क्षासन्निधियोग्यता ज्ञानादीन प्रमाणभावस्य सर्वत्रैव तर्कानुग्रहापेक्षा मुक्तश्च मनुना यस्तर्केण अनुसन्धत्ते सः धर्मं वेद नेतरः इति तदेव हि तर्क अनुगृहीत शास्त्रार्थ प्रतिष्ठापनं तर्क अनुगृहीत शास्त्रार्थ प्रतिष्ठापनं तत्र शास्त्रार्थ प्रतिष्ठापनं यद् तर्कानुगृहीतं वर्तते प्रतिष्ठापनम् इत्यत्र तर्क अनुगृहीतत्वम् अन्वयति अथवा तर्कानुगृहीतम् इति शास्त्रं तदर्थ प्रतिष्ठापने वक्तव्यमपेक्षया शास्त्रार्थ प्रतिष्ठापनं यद् तर्कानुगृहीतं तदेव मन्तव्यः इति उच्यते श्रुत्या इति तर्को हि नाम इत्युक्तं तर्कस्य लक्षणमुक्तम् अर्थस्वभावविषयेण सामग्रीविषयेण वा निरूपणेन अर्थविशेषे प्रमाणं व्यवस्थापयत् तदिति कर्तव्यतारूपम् ऊहापरपर्यायं ज्ञानम् इति अस्ति अत्र अविज्ञाततत्त्वे कारणोपपत्तितः तत्त्वज्ञानार्थम् ऊहस्तर्कः इति न्यायसूत्रम् तद् न्यायसूत्रं मनसि निधाय भगवान् एवं वदति तर्को हि नाम अर्थस्वभावविषयेण सामग्रीविषयेण वा इति अत्र श्रुतप्रकाशिका व्याख्यानम् अनुसृत्य अहम् अर्थवर्णनं करोमि यदा श्रुतप्रकाशिकायां द्विधा अर्थवर्णनं कृतमस्ति नभसः नीरूपत्वात् अचाक्षुषत्वम् उच्यते तत्र पंक्तिः अन्यथा भवेत् नील इति भवति नभसः नीरूपत्वात् अचाक्षुषत्वम् उच्यते किल नभः अचाक्षुषम् नीरूपत्वात् इति कश्चित् वदति तत्र अर्थस्वभावविषये निरूपणेन अर्थविशेषे प्रमाणव्यवस्थापनम् तत्र तार्किकाः नभः अचाक्षुषम्
नीरूपत्वादिति वदन्ति तद्रीत्या तत् कथम् अस्माकं सिद्धान्ते आकाशस्यापि प्रत्यक्षत्वं सिद्ध्यति तदनन्तरं पश्यामः नभसः नीरूपत्वात् यद् अचाक्षुषत्वम् उच्यते तद् अर्थस्वभावविषयनिरूपणेन अर्थस्वभावः अर्थः नभः तत्स्वभावः नीरूपत्वं तद्विषयकनिरूपणेन अर्थविशेषे अचाक्षुषत्वरूप अर्थविशेषे प्रमाणव्यवस्थापनम् अनुमानप्रमाणस्य व्यवस्थापनम् इति सामग्रीविषयेण निरूपणेन इत्यस्य उदाहरणं वैधहिंसा श्रेयस्करी इति उच्यते व्यवस्थापनम् अनुमितिरेव व्यवस्था व्यवस्थापनम् अनुमानम् तत्र प्रमाणव्यवस्थापनं प्रमाणस्य अनुमानस्य व्यवस्थापनम् अनुमानस्य व्यवस्थापनम् अनुमान अनुग्राहकत्वम् प्रमाणं हि नीरूपत्वात् नभसः अचाक्षुषत्वम् उच्यते किल अचाक्षुषत्वम् उच्यते किल तत्र किं भवति तर्कः कीदृशः भवितुमर्हति नभः यदि चाक्षुषं स्यात् तत् रूपवत् स्यात् इति तर्कः उच्यते किल सः तर्कः तत्र ग्राह्यः तत्र वैधहिंसा भवति वैधहिंसा श्रेयस्करी अग्निशोमवशीहिंसा श्रेयस्करी तत्र किं भवति तद्वाक्यं श्रेयस्करी इति या प्रमितिः तादृशप्रमितिजनकवाक्यं किम् अग्निशोमीयं पशुमालभते इति वाक्यं तद्वाक्यनिरूपणं क्रियते चेत् न हिंस्यात् इति वाक्यस्य वैधहिंसा व्यतिरिक्तविषयत्वम् उच्यते सामग्री विषयेण इत्यस्ति सामग्री वाक्यघटिता वाक्येन प्रमितिः जायते वैधहिंसा श्रेयस्करी इति मीमांससम्मतं वैधहिंसा श्रेयस्करी इति वाक्यं तादृश वाक्यजन्यप्रमितिः तादृशप्रमितिजनकवाक्यं किम् अग्निशोमीयं पशुमालभेते इति वाक्यं तद्वाक्यनिरूपणेन न हिंस्यात् सर्वा भूतानि इति वाक्यस्य वैधहिंसा व्यतिरिक्तविषयत्वम् उच्यते किल अयम् आशयः तत्र सामग्रीपदेन किम् उच्यते इति चेत् न हिंस्यात् सर्वा भूतानि इति वाक्यं वैधहिंसा व्यतिरिक्तविषयकम् इति अत्र स्थापनीयम् प्रमाणं तत्र किञ्चित् प्रमाणं वर्तते अनुमानं वा इत्यपि तत् प्रमाणं तेन प्रमाणेन वैधहिंसायाः तेन प्रमाणेन किं क्रियते न हिंस्यात् सर्वा भूतानि वाक्यमेव प्रमाणं किल तस्यैव एवं प्रमाण इत्येव भवतु केनचित् प्रमाणेन न हिंस्यात् सर्वा भूतानि इति निषेधस्य इति वाक्यस्य वैधहिंसा व्यतिरिक्तविषयकत्वम् उपपाद्यते वैधहिंसा व्यतिरिक्तविषयकत्व व्यवस्थापकत्वं प्रमाणं किं करोति एकं प्रमाणं न हिंस्यात् सर्वा भूतानि इति वाक्यं वैधहिंसा व्यतिरिक्तविषयकम् इति ज्ञानं जनयति एतद् जननार्थं यदग्निशोमीयं पशुमालभते इति वाक्यम् आनेतव्यं तद्वाक्यं वैधहिंसा श्रेयस्करी इति प्रमितिजनकवाक्यं वैधहिंसा श्रेयस्करी इति प्रमितिजनकवाक्यं परन्तु सामग्रीविषयेण इत्यस्ति किल सामग्रीविषयेण इत्यस्य व्याख्याने वाक्यनिरूपणेन इत्यस्ति
तत्र सामग्री प्रमाणं द्वयम् एकमेव वर्तते। एकक्षणम् अत्र लिखितमस्ति श्रेयस्करत्व प्रमितिजनकेति विशेषरूपत्वेन शीघ्रप्रवृत्त इष्टसाधनता प्रमिति सामग्री अवरुद्ध वैधिहिंसायां बलवदनिष्ठ साधनता ज्ञान सामग्री अंशे लभ्यते इत्येवं सामग्री विवेचनम् भावप्रकाशिकायां प्रमाणं व्यवस्थापनमिति नीलं नभः इति साक्षरत्वं न स्यात्। ज्ञानस्य निरूप आकाशविषयत्वं नास्ति अपि तु मेघादिविषयत्वमिति व्यवस्थापनम्। किञ्चित् अन्यथा लिखितमस्ति भावप्रकाशिकायां नीलम् इति शब्दः तत्र वर्तते। सुतप्रकाशिकायां नीलम् इति तु नास्ति, तत्र सुतप्रकाशिकायां नीलम् इति वर्तते। भावप्रकाशिकानुसारे ईषद् संशयः भवति। अत्र नभसः निरूपत्वात् अचाक्षरत्वम् उच्यते इत्युक्तं किल, तत्र क्लेशः मात्र तथैव भवतु। द्वितीयविषये सामग्रीविषयनिरूपणेन अर्थविशेषे प्रमाणव्यवस्थापनम् इत्युच्यते किल, सामग्रीविषयनिरूपणेन इति। पुनः तस्य विवरणं करोमि। यथा श्रुतप्रकाशिकं वैधहिंसा श्रेयस्करी इति काचित् प्रमितिः भवति। तादृशप्रमितिजनकवाक्यं अग्निशोमीयं पशुमालभते इति वाक्यं, तद्वाक्यनिरूपणमेव सामग्रीनिरूपणम् इत्युच्यते। इदं वाक्यं तादृशप्रमितिं प्रति सामग्री भवति। अतः सामग्रीनिरूपणेन अर्थविशेषे एतद्वाक्यनिरूपणेन किं भवति, न हिंस्यात् सर्वा भूतानि इति वाक्यं वैधहिंसा व्यतिरिक्तविषयम् इति अर्थविशेषे प्रमाणं व्यवस्थापयति। इति अर्थविशेषे प्रमाणं व्यवस्थापयति। प्रमाणशब्देन अग्निशोमीयं पुष्पमालभते इति वाक्यमेव स्वीकर्तव्यम्। तद्वाक्यं यदि ज्ञायते तदानीं न हिंस्यात् सर्वा भूतानि इति वाक्यं वैधहिंसा व्यतिरिक्तविषयकम् इति अस्माभिः ज्ञायते। प्रमाणशब्देन न हिंस्यात् इति वाक्यं स्वीक्रियताम्, तस्य व्यवस्थापनमेव अर्थविशेषव्यवस्थापनं तस्य वाक्यस्य जातम् इदानीं। सामग्री प्रमाणं तथा मास्तु। सामग्री शब्देन अग्निशोमीयं पशुमालभते इति वाक्यं स्वीक्रियते। तस्य सामग्री वैधहिंसा श्रेयस्करी इति प्रमितिं प्रति सामग्री अंतर्गतम् इदं वाक्यं। तद्विषयकज्ञानं यदि भवति तदानीं प्रमाणं ज्ञानं भवति चेत् अर्थविशेषे न हिंस्यात् सर्वा भूतानि इति वाक्यं वैधहिंसा व्यतिरिक्तविषयकम् इति यः अर्थविशेषः, तस्मिन् अर्थविशेषे प्रमाणं व्यवस्थापयति। प्रमाणम् इति शब्देन किं स्वीकर्तव्यमिति प्रश्नः। प्रमाणम् इति शब्देन किं स्वीकर्तव्यम्? अग्निशोमीयं पशुमालभते इति वाक्यमेव स्वीकर्तव्यम्। इदं वाक्यं किं करोति?
इदं प्रमाणं व्यवस्थापयत् अर्थविशेषे प्रमाणं व्यवस्थापयत् इदं प्रमाणम् अर्थविशेषे व्यवस्थितं यथा स्यात् तथा इदं करोति अर्थविशेषे वैधहिंसा व्यतिरिक्त विषयकत्वं न हिंस्यात् सर्वा भूतानि इति वाक्यं न हिंस्यात् सर्वा भूतानि इति वाक्यनिष्ठं यत् न हिंस्यात् सर्वा भूतानि इति वाक्यनिष्ठं यत् वैधहिंसा व्यतिरिक्त विषयकत्वं तत् अर्थविशेषशब्देन स्वीक्रियते तादृश अर्थविशेषे प्रमाणस्य व्यवस्थितिः भवति प्रमाणस्य व्यवस्थितिः चेत् प्रमाणस्य नाम नैंस्यात् सर्वा भूतानि इति प्रमाणस्य वा अर्थविशेषे अन्तर्भावः प्रमाणस्य अर्थविशेषो नाम वैधहिंसा व्यतिरिक्तस्थलं व्यतिरिक्तविषयकत्वं तादृशस्थले नहिंस्यादिति वाक्यस्य व्यवस्थापनं तथा नास्ति किल अत्र पङ्क्तिः नहिंस्यादिति वाक्यस्य वैधहिंसा व्यतिरिक्तविषयकत्वं यदुच्यते तत् सामग्रीविषयनिरूपणेन अर्थविशेषे प्रमाणव्यवस्थापनं विषयकत्वं निरूपणेन वैधहिंसा व्यतिरिक्त विषयकत्वं यदुच्यते अर्थविशेषे वैधहिंसा व्यतिरिक्त विषयकत्वे प्रमाणस्य नहिंसा सर्वा भूतानि इति प्रमाणस्य व्यवस्थापनं बहुदुक्तमेव समीचीनं नहिंसा सर्वा भूतानि इति प्रमाणस्य वैधहिंसा व्यतिरिक्त विषयकत्वे व्यवस्थापनं सामग्री पदेन वाक्यं स्वीकर्तव्यं वैधहिंसा श्रेयस्करी इति प्रमितिजनकवाक्यं सामग्रीपदेन स्वीकर्तव्यं नहिंस्यादिति वाक्यं प्रमाणपदेन स्वीकर्तव्यं वैधहिंसा व्यतिरिक्त विषयकत्वे अर्थविशेषे वैधहिंसा व्यतिरिक्तार्थे अस्य प्रमाणस्य नहिंसा सर्वा भूतानि इति प्रमाणस्य व्यवस्थापनं कदा भवति इदं वाक्यं यदा ज्ञायते तदानीं इदं वाक्यं न ज्ञायते चेत् न भवति किल इति व्याख्यानं कृतमस्ति यद्वा इत्यस्य अर्थस्वभावविषयनिरूपणं नाम बाध्यत्व अबाध्यत्वनिरूपणम् इति व्याख्यानं कृतमस्ति कारणदोषस्य बाधकप्रत्ययस्य वा भावाभावनिरूपणेन प्रमाणस्य विषयविशेषपरिच्छेदकत्वनिश्चयः विवक्षितः इति यद्वा इति पक्षान्तरमुक्तं वयं प्रथमपक्षरीत्या वदामः परन्तु अत्र भावप्रकाशिकायाः समन्वयस्तु द्रष्टव्यः नीलम् इति शब्दः अत्र वर्तते कथञ्चित् योजनं कर्तव्यम् आकाशः निरूपवान् इति प्रत्यक्षं तत्र आकाशनिरूपत्वात् तादृशप्रत्यक्षविषयत्वं न सम्भवति अतः प्रत्यक्षं तावत् मेघविषयकमेव इति व्यवस्थापनं नील शब्दः वर्तते परन्तु प्राचीनकाले एव अत्र नील इत्यत्र शोधनं कृतमस्ति बहुभिः